नमो नमः प्रियछात्रेभ्यः। स्वागतम् अस्यां संस्कृतकक्षायां। Children, let us study some Sanskrit sentences about my family. मम परिवारः। तन्वी वदति आगच्छ सान्वी मम परिवारे। सान्वी वदति आम् आगच्छामि। तव परिवारे कति सदस्याः सन्ति? तन्वी वदति मम परिवारे 7 सदस्याः सन्ति। सर्वे स्नेहेन वसन्ति। सान्वी वदति ते के सन्ति? तन्वी वदति मम जनकः अम्बा पितामह पितामही अग्रजः अनुजः भगिनी च। सान्वी वदति शोभनं। तव जनकः किं करोति? तन्वी वदति सः सैनिकः अस्ति। देशस्य रक्षणं करोति। सान्वी वदति तव अम्बा किं करोति? तन्वी वदति सा गृहिणी अस्ति। भोजनं पचति। सान्वी वदति अन्ये सदस्याः किं कुर्वन्ति? तन्वी वदति मम अग्रजः अनुजः भगिनी च महाविद्यालयं गच्छन्ति। ते तत्र ध्यानेन पठन्ति। सान्वी वदति बाढं सर्वे कार्यमग्नाः। तन्वी वदति आम् सत्यं पितामहः अपि मन्दिरस्य कार्यं करोति। पितामही कथां श्रावयति। सान्वी वदति तन्वी तव परिवारः सुखी परिवारः। तन्वी वदति सखी धन्यवादः पुनः मिलामः।